गणेशशारदा गुरुभ्यो नमः। ॐ नमः चण्डिकादेव्यै नमः। ॐ मन्द्राक्षरमयीं देवीं मातृकारूपधारिणीं नवदुर्गात्मिकां साक्षात् कन्याम् आवाहयाम्यहम्। मन्द्राक्षरमयीं देवीं मातृकारूपधारिणीं नवदुर्गात्मिकां साक्षात् कन्याम् आवाहयाम्यहम्। मन्द्राक्षरमयीं देवीं मातृकारूपधारिणीं नवदुर्गात्मिकां साक्षात् कन्याम् आवाहयाम्यहम्। ॐ कुमारी त्रिमूर्ति च कल्याणी रोहिणी तथा कालिका चण्डिका शाम्भवी दुर्गा सुभद्राम्बिका देवीं नमः। ॐ जगत्पूज्ये जगद्वन्द्ये सर्वशक्तिस्वरूपिणी पूजां गृहाण कौमारी जगन्मातर्नमोऽस्तु ते। त्रिपुरां त्रिपुराधारां त्रिवर्षां ज्ञानरूपिणीं त्रैलोक्यवन्दितां देवीं त्रिमूर्तिं पूजयाम्यहम्। कलात्मिकां कलातीतां कारुण्यहृदयां शिवां कल्याणजननीं देवीं कल्याणीं पूजयाम्यहम्। अणिमादिगुणाधाराम् अकाराध्याक्षरात्मिकाम् आनन्दशक्तिकां लक्ष्मीं रोहिणीं पूजयाम्यहम्। कामाचारीं शुभां कान्तां कालचक्रस्वरूपिणीं कामदां करुणोदारां कालिकां पूजयाम्यहम्। चण्डवीरां चण्डमायां चण्डमुण्डप्रभञ्जिनीं पूजयामि सदा देवीं चण्डिकां चण्डविक्रमां। सदानन्दकरीं शान्तां सर्वदेव नमस्कृतां सर्वभूतात्मिकां लक्ष्मीं शाम्भवीं पूजयाम्यहम्। दुर्गमे दुस्तरे कार्ये भवदुःखविनाशिनीं पूजयामि सदा भक्त्या दुर्गां दुर्गार्तनाशिनीं। सुन्दरीं स्वर्णवर्णाभां सुखसौभाग्यदायिनीं सुभद्रजननीं देवीं सुभद्रां पूजयाम्यहम्। ॐ कुमारी त्रिमूर्ति च कल्याणी रोहिणी तथा कालिका चण्डिका शाम्भवी दुर्गा सुभद्राम्बिका देवीं नमः। ॐ नमः चण्डिकादेव्यै नमः। ॐ